कृच्छ्रसाध्यवाद्यलक्षण निमित्तपूर्वरूपाणां मध्यमे बले कालप्रकृतिदूष्याणां सामान्यन्यतमस्य च गर्भिणी वृद्धबालानां नात्युपद्रवपीडितम् शस्त्रक्षाराग्निकृत्यानामनवं कृच्छ्रदेशजं विद्यादेकपथं रोगं नातिपूर्णचतुष्पदं द्विपथं नातिकालं वा कृच्छ्रसाध्यं विदोषजम् चरक सूत्र 10th chapter. If you split this particular shloka, निमित्त पूर्वरूपाणां मध्यमे बले काल प्रकृति दूष्याणां सामान्ये अन्यतमस्य च गर्भिणी वृद्ध बालानां न अति उपद्रव पीडितं शस्त्र क्षार अग्निकृत्यानाम् अनवं कृच्छ्रदेशजं विद्यात् एकपथं रोगं न अतिपूर्ण चतुष्पदं द्विपथं न अतिकालं वा कृच्छ्रसाध्यं विदोषजम्.